भद्राय अग्निनेत्राय घोर सकललोकाय सर्वभूताय सत्य नमस्ताम्राय चारुणाय च नमः शृंगाय च पशुपतये च नमः भुग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षे भ्यो हरिकेशे भ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च